Namaste devotees. A day like this has come after 1 year because today it is full moon day of Magha Maas. The speciality of this full moon day is that today Saubhagya Yoga has come on this full moon day. So, on this rare day, let's listen to a very rare mantra of Lord Narasimha. This mantra is told by Lord Rama himself. By listening to this mantra today, a life similar to heaven will be obtained. The word used in the mantra is Swargastu Shashwataha. Also, after this life, heaven will be obtained. Listen to this mantra every day in the morning for at least 10 minutes. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. पठन्ति ये द्विजराजस्तेषां स्वर्गस्तु शाश्वतः। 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 पठन्ति ये द्विजराजस्तेषां स्वर्गस्तु शाश्वतः।